श्रीगुरुभ्यो नमः। वन्दे वेदान्तदेशिकं। श्रीदशावतारस्तोत्रम्। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् इति भगवद्वचनं। तदाधारेण वैकुण्ठवासी श्रीमहाविष्णुः विविधकालविशेषेषु विविधवेषेषु पत्न्या सह भुवि अवतरति। भगवदवताराः असङ्ख्याकाः। अजायमानः बहुधा विजायते इति यस्य जन्मस्वीकारस्य भुवि आवश्यकतैव नास्ति, सोऽपि दुष्टसंहाराय शिष्टरक्षणाय च भुवि अवतरति इत्यर्थः। दशावताराः लोके अत्यन्तप्रथिताः। मत्स्य, कूर्म, वराह, नृसिंह, वामन, परशुराम, बलराम, कृष्ण, कल्की इति दशावताराः उच्यन्ते। एतेषां मुख्योद्देशस्तु दुष्टशिक्षणं शिष्टरक्षणमित्येव। तथापि देशकालानुगुण्येन विविधेषु स्वरूपेषु भगवतः रूपग्रहणं यद्यद्रूपं गृह्यते तत्तत् स्वभाव धर्माद्यनुसृत्य भगवतः लीलाः प्रदर्श्यन्ते। श्रीवेदान्तदेशिकविरचित दशावतारस्तोत्रे उक्तेषु 13 श्लोकेषु कविः एते एव अवताराः वर्ण्यते विपुलतया। तद्रक्ष्यामः वयम् एकैकशः। आदौ प्रथमः श्लोकः। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि सन्निधत्तां सदा हृदि। देवो नः शुभमातनोतु दशधा निर्वर्तयन् भूमिकां रङ्गे धामनि लब्धनिर्भररसैः अध्यक्षितो भावुकैः यद्भावेषु पृथग्विधेष्वनुगुणान् भावान् स्वयं बिभ्रति यद्धर्मैरिह धर्मिणी विहरते नानाकृतिर्नायिका। भगवदवतारमङ्गलशासनकाले मङ्गलाशासनम् इति स्तुतिः स्तोत्रम् इति। तत्काले दशावतारान् स्तोतुकामः कविः आदौ तदवतारविशेषः तेषां सूत्रधारः श्रीरङ्गनाथ अर्थात् श्रीरङ्गक्षेत्रे विद्यमानः आराध्यमूर्तिः श्रीरङ्गनाथः तद्विषयकं वस्तुनिर्देशरूपं मङ्गलमाचरति। अपि च रङ्गनाथ अथवा रङ्गे धामनि इत्यत्र प्रयुक्तः रङ्गशब्दः लोके रङ्गभूमौ अर्थात् नाटकचित्रादि प्रदर्शनकाले प्रयुज्यमाणां वेदिकामपि सूचयति। अत्र लोके देवशब्दोऽपि उपयुक्तः। श्लोकेऽस्मिन् देवः अर्थात् क्रीडनपरः। दिव्क्रीडायाम् इत्यस्मात् धातोः समुत्पन्नोऽयं देवशब्दः। एकेन आङ्ग्लकविना एवमुक्तम् अयं प्रपञ्चः रङ्गभूमिः, वयं सर्वेपि अत्र नटीनटाः इतिवत् एतादृशीं भूमिकामेव प्रदर्शयति कविः अस्मिन् श्लोके। नाटकं नाम नटः स्यात्, कथा स्यात्। नाटकं यदा प्रदर्श्यते तदा तद्द्रष्टुं प्रेक्षकाः अपि स्युः। कथनानुगुण्येन नटः नवरसान् स्वाभिनयेषु प्रदर्शयन्नेव स्वस्य नटनं निर्वर्तयति। यद्दृष्ट्वा रसिकाः भावास्वादकाः सन्तः अनन्तम् आनन्दम् अनुभवेयुः। भगवता शुकेनापि भागवतकथाश्रवणप्रसङ्गे
उक्तमित्थं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः। एनामेव भावनां प्रकटयति कविरत्र। आदौ श्लोकान्वयं पश्यामः। यो देवः दशधा भूमिकां निर्वर्तयन् रङ्गे धामनि लब्धनिर्भररसैः भावुकैः अध्यक्षितः या नायिका पृथग्विधेषु यद्भावेषु अनुगुणान् भावान् स्वयं बिभ्रति यद्धर्मैः धर्मिणी नानाकृतिः इह विहरते नः शुभम् आतनोतु। प्रतिपदार्थस्तावत् यो देवः यः देवः क्रीडासक्तः इति दशधा दशविधानैः भूमिकां रूपं निर्वर्तयन् धारयन् रङ्गे धामनि श्रीरङ्गक्षेत्रे लब्धनिर्भररसैः लब्धैः अत्यन्तभोग्ययुक्तैः भावुकैः रसिकैः अध्यक्षितः सेवितः अर्थात् नायकत्वेन अङ्गीकृतः इति। या नायिका या च तस्याः देवी देवस्य देवी पृथग्विधेषु विविधेषु विधानेषु यद्भावेषु येषु येषु भगवदवतारविशेषेषु अनुगुणान् तत्तद् अवतारानुगुण्येन भावान् भावनाः स्वयं बिभ्रति स्वयं सङ्कल्पबलात् स्वयं धारयति। यद् धर्मैः शरणागतरक्षणरूपधर्मः धर्मिणी स्वयं धर्मस्वरूपं सन्धार्य अत एव नानाकृतिः नानाविधासु आकृतिषु इह विहरते अत्र भुवि भर्त्रा सह लीलारसानुभावपुरस्सरं सञ्चरति सा च नः अस्मभ्यो शुभं मङ्गलानि आतनोतु वितरतु विस्तारयतु इत्यर्थः। आहत्य तात्पर्यं तावत् अत्र नः शुभम् आतनोतु इति मङ्गलमाचरति कविः प्रथमश्लोके। कः का वा अस्मभ्यो मङ्गलमातनोतु इति विचारे उभौ मङ्गलं वितनुतः इत्यवगम्यते। अर्थात् उभौ नायिका नायकश्च। कौ उभौ इत्युक्ते देवी देवश्च। अत्र श्लोके प्रतिपादितं देवी देवः इति। अत्र रङ्गभूमिः अथवा वेदिका स्त्रीरङ्गक्षेत्रं नटः स्वयम् अवतारभूतः भगवान् नटी तत्पत्नी च। अयं नटः विविधपात्रेषु प्रविश्य तद्गतभावान् प्रदर्श्य प्रेक्षकान् रञ्जयति। अत्र प्रेक्षकाः भगवद्भक्ताः विविधेषु वेषेषु स्वनायकं नटन्तं दृष्ट्वा मनांसि रञ्जयन्ति। लब्धनिर्भररसैः भावुकैः अध्यक्षितः रङ्गे धामनि दशधा भूमिकां निर्वर्तयन् इति वाक्यमत्र। अयमेको क्रीडनपटुः देवः विविधेषु वेषेषु वस्तुतः दशसु पात्रेषु श्रीरङ्गक्षेत्रमेव रङ्गभूमिं कृत्वा भावुकैः तद्भक्तैः सेवितः सन् इति भावः अस्य वाक्यस्य। अयमेको नायकः तदनुगुणा अनुरूपा च नायिका अपि अपेक्षते खलु। अतः भगवान् यद्यद्रूपं स्वीकरोति तत्तुल्यं रूपं स्वयं तस्य पत्नी अपि धरति इति। तदनुगुणभावान् सापि स्वयं प्रकटयति। एवम् उभौ अपि धर्मसंस्थापनार्थं विविधरूपेषु सञ्चरन्तौ अस्मभ्यो मङ्गलम् आतनोतु इति प्रार्थनारूपः अयमेकः प्रथमः श्लोकः। अत्र कश्चन सूक्ष्मांशः अवधेयः। अक्षरशः श्लोके देवो न शुभमातनोतु इत्युक्तम्। अतः केवलं देव एव अस्माकं शुभम् आतनोतु इति भावः स्यात्। किञ्च तदग्रे उक्तं देव्या सह या च देवी येन येन रूपेण
भगवान् अवतरति तदनुगुणरूपेण सापि अवतारेषु भागं गृह्णाति इत्यर्थः उक्तः। अतः अनयोः समन्वित आशीः अथवा शुभम् अस्माकं भवतु इत्यर्थे न कोऽपि दोषः। स्तोत्रस्य बीजरूपविषयोपस्थापनापि दशावतारप्रसङ्गः अस्मिन् श्लोके निर्दिष्टः। द्वितीयं श्लोकम् अग्रे पश्यामः वयं। निगमान्तमहादेशिकाय नमः। ಶ್ರೀ ವೇದಾಂತ ದೇಶಿಕ ವಿರಚಿತಂ ದಶಾವತಾರ ಸ್ತೋತ್ರಂ. ಶ್ರೀಮಾನ್ ವೆಂಕಟನಾಥಾರ್ಯಃ ಕವಿತಾರ್ಕಿಕ ಕೇಸರಿ ವೇದಾಂತಾಚಾರ್ಯವರ್ಯೋ ಮೇ ಸನ್ನಿಧತ್ತಾಂ ಸದಾ ಹೃದಿ सन्निधत्तां सदा हृदि. देवो न शुभमातनोतु दशधा निर्वर्तयन् भूमिकां रङ्गे धामनि लब्धनिर्भररसैः अध्यक्षितो भावुकैः. यद्भावेषु पृथक् विधेष्वनुगुणान् भावान् स्वयं बिभ्रति. यद्धर्मैरिह धर्मिणी विहरते नानाकृतिर्नायिका.